इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। आदौ मुख्यवार्ताः। गृहमन्त्री अमितशाहः प्रोक्तवान् यत् नरेन्द्र मोदी प्रशासनस्य समग्र दृक्पातेन भारतस्य स्वास्थ्य सेवा प्रणाली उन्नता कृतास्ति। भूकम्प प्रभाविते म्यांमारदेशे भारतद्वारा साहाय्योद्धार कार्याणि विधीयन्ते। सेना समूहः श्वः आरभ्य स्वचिकित्सा सेवाः स्थापयिष्यति। उत्तरप्रदेशे एकं बृहत्तमं प्रशासनिकं पुनर्स्थापनं कृत्वा इलाहाबादोच्च न्यायालयेन 82,500 संख्यकाः न्यायाधिकारिणः स्थानान्तरिताः। भारतीय वायुसेना ग्रीसदेशे समारप्स्यमाणे बहुराष्ट्रिय वायु अभ्यासे इनियोकॉस 25तमे भागं स्वीकरिष्यति। ईद उल फित्र इति उत्सवः अद्य सम्पूर्णे देशे धार्मिकोल्लासेन सह आमान्यते। अपि च IPL इति क्रिकेट स्पर्धा मालिकायां मुम्बई इंडियन्स दलम् अद्य सायं वानखेड़े क्रीडाङ्गणे कोलकाता नाइट राइडर्स दलं स्पर्धिष्यति। अथ वार्ताः विस्तरेण। केन्द्रीय गृहमन्त्री अमितशाहः अद्य हरियाणायाः हिसारे महाराजा अग्रसेन चिकित्सकीय महाविद्यालये नवनिर्मितस्य गहनोपचारैकांशस्य महाराज्ञः अग्रसेनस्य च भव्याः प्रतिमायाः उद्घाटनं कृतवान्। असौ महाविद्यालयस्य स्नातकोत्तर छात्रावासस्य चापि शिलान्यासं कृतवान्। अत्रावधौ अमितशाहः प्रोक्तवान् यत् नरेन्द्र मोदी प्रशासनस्य समग्र दृक्पातेन भारतस्य स्वास्थ्य सेवा प्रणाली उन्नता कृतास्ति। कार्यक्रमे एतस्मिन् मुख्यमन्त्री नायब सिंह सैनी, स्वास्थ्यमन्त्री आरती रावः, लोकनिर्माणमन्त्री रणबीर गंगवा, हिसारस्य विधायकः सावित्री जिन्दलः, कुरुक्षेत्रस्य सांसदः नवीन जिन्दलः च उपस्थिताः आसन्। विदेश मन्त्रालयेन शुक्रवासरे म्यांमारदेशस्य भूकम्पेन दुष्प्रभावितस्य उह्लाथीनमठ इत्यत्र उद्धारकार्यं समारब्धम्। सेनादलं श्वः प्रभृतिः चिकित्सा सेवाः करिष्यति। विदेश मन्त्रालयस्य अनुसारेण राष्ट्रियापत्मोचन बलेन भूकम्पे बौद्धमठे ग्रस्तानां प्रायः 70,100 भिक्षुकाणां रक्षणार्थं ब्रह्मा इति अभियानं प्रारब्धम्। तत्रैव म्यांमारदेशेन 7 दिवसानां राष्ट्रिय शोकः घोषितः। अत्रावधौ राष्ट्रियध्वजः अस्मिन् देशे अर्धनतो भविष्यति। शुक्रवासरे समागतेन भूकम्पेन मृतकानां संख्या 1700 यावत् जाता। उत्तरप्रदेशे एकं बृहत्तमं प्रशासनिकं पुनर्स्थापनं कृत्वा इलाहाबादोच्च न्यायालयेन 82,500 संख्यकाः न्यायाधिकारिणः स्थानान्तरिताः। येषु 37,200 संख्यकाः अतिरिक्त जनपद सत्र न्यायाधीशाः, 7,200 संख्यकाः वरिष्ठाः व्यवहार न्यायाधीशाः, 39,100 संख्यकाः कनिष्ठस्तरीयाः व्यवहार न्यायाधीशाः च सम्मिलिताः विद्यन्ते। अस्य वर्षस्य वार्षिक स्थानान्तरणस्य अयम् आदेशः ह्यः सायं इलाहाबादोच्च न्यायालयस्य संयुक्त पंजीयकः सतीश कुमार पुष्करः श्रावितवान्। सर्वे अधिकारिणः आदिष्टाः यत् ते तात्कालिकरूपेण नवीने स्थाने पदभारग्रहणं स्वीकुर्युः इति। कानपुरे सर्वाधिक संख्यायां 13 न्यायाधीशानां स्थानान्तरणं जातम्। अपरत्र अलीगढ़तः 11, बरेलीतः च 5 न्यायाधीशाः स्थानान्तरिताः। भारतीय वायुसेना अद्यारभ्य ग्रीस देशे समारप्स्यमाणे बहुराष्ट्रिय वायु अभ्यासे इनियोकॉस 25तमे भागं स्वीकरिष्यति। 12 दिवसात्मकस्य अभ्यासस्यास्य आतिथ्यं ग्रीसदेशस्य हेलेनिक वायुसेना विदधाति। अभ्यासोऽयं एलिस इत्यस्य ऐतिहासिक क्षेत्रे एन्ड्राविडा एयरबेस इत्यत्र समायोजयिष्यते। अभ्यासः एषः अप्रैल मासस्य 11 दिनाङ्कं यावत् प्रचलिष्यति। अवधेयं वर्तते यत् भारतीय वायुसेनायाः विमानेषु योद्धृविमानानि IL-78, C-17, Su-30, MKI
इत्येतानि सम्मिलितानि सन्ति। अनेन हि अभ्यासेन विभिन्न देशानां वायुसेनासु अन्ताराष्ट्रिय सहयोगः, समन्वयम्, अन्तासञ्चालन प्रक्रियाः समेधिताः भविष्यन्ति। अयमभ्यासः योजना विनिर्मातुं संयुक्त वायु अभियानेषु प्रशिक्षण सम्बद्धान् अवसरान् प्रदास्यति, अपि च कठिन वायु युद्ध परिदृश्ये युद्धनीतिम् अपि परिभाषयिष्यति। प्रियाः श्रोतारः, संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। वित्तमन्त्री निर्मला सीतारामन इत्येषा श्वः नवदिल्ल्यां नीति NCAER राज्यार्थिकमञ्चस्य वेबफलकस्य शुभारम्भं करिष्यति। राष्ट्रियानुप्रयुक्तार्थिकानुसन्धान परिषदः सहयोगेन नीत्यायोगेन इदं फलकं विकसितं जातम्। एतस्मिन् वेबफलके एकनवत्यधिक वर्षाभ्यां त्रयोविंशत्यधिक-द्वाविंशत्यधिक-द्विसहस्रतमवर्षयोः भूयोऽपि 30 वर्षाणाम् अवधये सामाजिकार्थिक राजकोषीय मापदण्डेषु शोधप्रतिवेदनेषु पत्रेषु राज्यवित्तेषु च विशेषज्ञानां टिप्पणीनां दत्तांशाः समुपलब्धाः विद्यन्ते। इदं हि निश्चप्रचं राजकोषीय जनसांख्यिकीय समार्थिक दिशानाम् अवबोध प्रक्रियां सरलतया सुलभ दत्तांशस्य उपयोगकर्तॄणाम् अनुकूल प्रारूपे सौविध्य प्रदानं करिष्यति। केन्द्र सर्वकारस्य कर्मचारिणां कृते एकीकृत निवृत्ति वेतन योजना UPS इति श्वः आरभ्य प्रभाविता भविष्यति। UPS इतीदं केन्द्र सर्वकारेण राष्ट्रिय निवृत्ति वेतन व्यवस्थायाः अन्तर्गतं विकल्परूपेण प्रवर्तितम् अस्ति। पेंशन निधि विनियामक विकास प्राधिकरणेन PFRDA इत्यनेन सद्य एव UPS इत्येतस्य परिचालनस्य कृते विनियमाः अधिसूचिताः। एते नियमाः केन्द्र सर्वकारस्य कर्मचारिणां त्रिभिः समूहैः सम्बद्धाः सन्ति। प्रथमे वर्गे 25-2000 अप्रैल मासस्य प्रथम दिनाङ्कपर्यन्तं सेवायां विद्यमानः केन्द्र सर्वकारस्य कर्मचारी अन्तर्भवति। ईद उल फित्र इति उत्सवः अद्य सम्पूर्णे हि देशे धार्मिकोल्लासेन सह आमान्यते। अयमुत्सवः रमजानोत्सवस्य समापनस्य प्रतीको विद्यते। ईदगाह मस्जिदस्थानेषु नमाजिति समर्पयितुं जनाः नानाविधेषु परिधानेषु सज्जाः सन्तीति। जनाः पारस्परिकरूपेण ईद उत्सवस्य वर्धापनानि अपि प्रदत्तवन्तः। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपतिः जगदीप धनखडः, प्रधानमन्त्री नरेन्द्र मोदी च ईद उल फित्र इत्येतस्य उत्सवस्य शुभावसरे देशवासिभ्यः शुभकामनाः प्रदत्तवन्तः। प्रधानमन्त्री नरेन्द्र मोदी अप्रैल मासस्य 29 दिनाङ्के कटरातः कश्मीराय प्रथमं वन्दे भारत एक्सप्रेस रेलयानाय हरितध्वजं प्रदर्शयिष्यति। केन्द्रीय मन्त्री जितेन्द्र सिंहः जम्मूप्रदेशे संवाददातृभिः सह प्रोक्तवान् यत् प्रधानमन्त्री अप्रैल मासस्य 29 दिनाङ्के ओधमपुरं सम्प्राप्स्यति। वन्दे भारत रेलयानेन जम्मू श्रीनगरयोः यात्रायाः समयः अल्पो भविष्यति। केन्द्रीय स्वास्थ्य राज्यमन्त्री अनुप्रिया पटेलः प्रोक्तवती यत् आयुष्मान् भारत योजनायाः अन्तर्गतं 50-100 मिलियन संख्यकाः महिलाः इदानीं यावत् स्तनकर्करोगस्य परीक्षणं कारितवत्यः। नवदिल्ल्यां ब्रेस्ट इमेजिंग सोसाइटी ऑफ इंडिया इत्यनेन आयोजितं मध्यसत्रं मिड टर्म बेसिकॉन 25-2000 सम्बोधयन्ती सा उक्तवती यत् अशेषे हि देशे 200 दैनिकोपचार कर्करोग केन्द्राणि स्थाप्यन्ते। उत्तराखण्ड राज्यस्य राजधान्यां देहरादून नगरे कुट्टू इत्येतस्य पिष्टं खादित्वा केचन जनाः रोगिणः सञ्जाताः। ते उपचाराय चिकित्सालये पञ्जीकारिताः। वरिष्ठारक्षि अधीक्षकेण अजय सिंहेन सूचितं यत् विभिन्नेभ्यः आपणेभ्यः भण्डागारेभ्यः च पिष्टानि क्रेतानि आसन्। IPL इति क्रिकेट प्रतिस्पर्धायां मुम्बई इंडियन्स दलम् अद्य सायं 7:30 वानखेड़े प्रांगणे कोलकाता नाइट राइडर्स दलेन सह स्पर्धिष्यते। तत्रैव ह्यः स्पर्धायां राजस्थान रॉयल्स दलेन चेन्नई सुपर किंग्स इत्येदं दलं 6 धावनाङ्कैः पराजितम्। इति वार्ताः।